జగిత్యాల జిల్లా పలాస సహస్రలింగాల దేవాలయంలో తొలి ఏకాదశి పర్వదినాన బుధవారం రోజున శివకేశవుల అభిషేకాలు మరియు ప్రత్యేక పూజా అర్చనలు నిర్వహించారు. ఈ కార్యక్రమంలో శివాంజనేయ స్వామి సేవా సమితి సభ్యులు, అయ్యగారు ట్రస్ట్ సభ్యులు, భక్తులు, మహిళలు తదితరులు పాల్గొన్నారు. सर्वेश्वराय सदाशिवाय महादेवाय नमः। नमः शंभवे नमयो भवे नमः शंकराय गुरुवारकमय बंधनाद्योक्तो श्रीमामदातो एतेदात्रमैनं भागमचंदवे तान्ययससाह मुतवे साह अन्येनाप्यासमुद्रावे मुद्रमे पाई सदा शिव हरि यो औषधीषु यो रुद्राय नमः आविर्गीर्भे यदतो नमः कामच्च मे सौमनश्च मे भद्रञ्च मे श्रेयश्च मे यश्च मे भगच्च मे द्रविणञ्च मे एन्ताज मे दत्ताज मे शोच मे सीरञ्च मे लयच्च मरुतञ्च मे क्ष्मञ्च मे नामयच्च मे जीवादच्च मे दीर्घायुत्तं च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे सेनञ्च मे मे एकादश मे त्रयोदश मे पञ्चदश मे सप्तदश मे नवदश मे एकाविगुञ्चच्च मे त्रयोविगुञ्चच्च मे पञ्चविगुञ्चच्च मे सप्तविगुञ्चच्च मे नवविगुञ्चच्च मे एकात्रिगुञ्चच्च भुवनश्च भुवनाधिपतिश्च पीडा देवतानि शीर्ष श्रीदेवदूतवाच पृथिवी मातरमायुष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवदिष्याम्यमनस्तेभ्यश्च देवायो प्रजासृजेति नारायणात्मानो जायते नारायणात्मानि संवायुज्योतिविकुचश्रेषुधारिणि नारायणात्मो जायते नारायणाद्रुद्रो जायते नारायणेन्द्रो जायते नारायणात् प्रजापते प्रजायन्ते नारायणात् नारायणे वेदकुं सर्वं नारायणाच्च भव्यं नारायण प्रलीयन्ते नारायणो नारायणः ब्रह्मा नारायणः शिवच्च नारायणः च नारायणः वेदकुं सर्वं यद्भूतं निच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो शुद्धो देवो एको नारायणः द्वितीयो चिकच्चितो एवं वेद सविष्णुरेव भवति सविष्णुरेव भवति मयूरेति विद्यते प्रजापत्यं रायस्पोजं गोपत्यं मुष्णमस्तते तथा मुष्णमस्तते य एवं वेद प्रत्ययोमिति या मुख्यमुच्यते योगी जन्म संसारबन्धनातो ॐ नमो नारायणेति मन्त्रपासवाय समाप्तिमवाप्नोति य एवं वेद इत्युपनिषदो नमोतो सहन पुनक्तो आवृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादो स भूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुषये वेदकुं सर्वं यद्भूतं यच्छभव्यं उदामृतत्वशेषानः यदन्येनातिरोहति एतावानस्य महिमा अतो जायागुः स पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जग्रामतो शासनानशने अपि तस्मात् विराट जायत विराजो अधिपुरुषः तजातो अत्यरिच्यत तस्समिदः कृताः देवा यद्यज्ञं तन्वानाः नं पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन्न पुरुषं जातमग्रतः तेन देवा यजन्त साज्यरसयच्चये तस्माज्जज्ञा सर्वहुतः न सस्सामानि जिग्गिरे चन्द्रावयः एके चोपयादत गावो हजिग्गिरे तस्मादो ज्ञाता जावयः यत्पुरुषं वेदतुः कथिता विकल्पयन् मुखं किमजातः चक्षो सूर्यो अजायत मुखादीन्द्रच्चाग्निश्च प्राणाद्वा भूमिर्देशस्य श्रोत्रादो वेद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमान सदन्ते तत्पुरुषस्य विश्व
विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं तमसस्परस्तात् सर्वान् विद्वानमृतयः भवति नान्यपन्देवेभ्यो जातः नमो ऋषाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्तैवं ब्राह्मणो विद्यातो तस्य देवा असन्वसे ईच्यते लक्ष्मी च पत्नवो अहोरात्रे पार्श्वे नक्षत्राणि ऋषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तुद्विपदे चं चतुष्पदे ॐ शान्ति शान्ति शान्तिः देवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलप्रमदनाय नमो नमः सर्वभूतपदमानन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वे ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म शिवो मे अस्तु सदा शिवो शिवकेशव देवताभ्यो नमो नमः एकादशी पर्वकाले वयादि पंचामृताभिषेकन स्नानानन्तरेण शुद्धोदक स्नानं